भगवते वासुदेवाय। श्रीशुक उवाच आसीद्गिरिवरो राजं स्त्रिकूट इति विश्रुतः क्षीरोदेनावृतः श्रीमान् योजनायुतमुच्छ्रितः तावता विस्तृतः पर्यक्त्रिभिः शृङ्गैः पयोनिधिं दिशः खं रोचयन्नास्ते रौप्यायस हिरण्मयैः अन्यैश्च ककुभः सर्वा रत्नधातुविचित्रितैः नानाद्रुमलतागुल्मैर्निर्घोषैर्निर्झराम्भसाम् स चावनिज्यमानाङ्घ्रिः समन्तात्पयवोर्मिभिः करोति श्यामलां भूमिं हरिन्मरकदाश्मभिः सिद्धचारणगन्धर्वविद्याधरमहोरगैः किन्नरैरप्सरोभिश्च क्रीडद्भिर्जुष्टकन्दरः यत्र सङ्गीतसन्नादैर्नदद्गुहममर्षया अभिगर्जन्ति हरयः श्लाघिनः परशङ्कया नानारण्यपशुव्रातसङ्कुलद्रोण्यलङ्कृतः चित्रद्रुमसुरोद्यानकलकण्ठविहङ्गमः सरित्सरोभिरच्छोदैः पुलिनैर्मणिवालुकैः देवस्त्रीमज्जनामोदसौरभाम्बनिलैर्युतः तस्य द्रोण्यां भगवतो वरुणस्य महात्मनः उद्यानमृतुमन्नाम आक्रीडं सुरयोषिताम् सर्वतोऽलङ्कृतं दिव्यैर्नित्यं पुष्पफलद्रुमैः मन्दारैः पारिजातैश्च पाटलाशोकचम्पकैः चूतैः प्रियालैः पनसैराम्रैराम्रातकैरपि क्रमुकैर्नालिकेरैश्च खर्जूरैर्बीजपूरकैः मधुकैः सालतालैश्च तमालैरसनार्जुनैः अरिष्टोदुम्बरप्लक्षैर्वटैः किंशुकचन्दनैः पिचुमन्दैः कोविदारैः सरलैः सुरदारुभिः द्राक्षेक्षुरम्भाजम्बोभिर्बदर्यक्षाभयामलैः बिल्वैः कपित्थैर्जम्बीरैर्वृतो भल्लातकादिभिः तस्मिन् सरस्सु विपुलं लसत्काञ्चनपङ्कजं कुमुदोत्पलकल्हारशतपत्रश्रियोर्जितं मत्तषट्पदनिर्घुष्टं शकुन्तैश्च कलस्वनैः हंसकारण्डवाकीर्णं चक्राह्वैः सारसैरपि जलकुक्कुटको यष्टिदात्यूहकुलकूजितं मत्स्यकच्छपसञ्चारचलत्पद्मरजः पयः कदम्बवेतसनलनीपमञ्जुलकैर्वृतं कुन्दैः कुरबकाशोकैः शिरीषैः कुटजेङ्गुदैः कुब्जकैः स्वर्णयूथेभिर्नागपुन्नागजातिभिः मल्लिकाशतपत्रैश्च माधवीजालकादिभिः शोभितन्तीरजैश्चान्यैर्नित्यर्तुभिरलन्द्रुमैः तत्रैकदा तद्गिरिकाननाश्रयः करेणुभिर्वारणयूथपश्चरन् सकण्टकान् कीचकवेणुवेत्रवद्विशालगुल्मं प्ररुजन् वनस्पतीन् यद्गन्धमात्राद्धरयो गजेन्द्राव्याघ्रादयो व्यालमृगाः सखड्गाः महोरगाश्चापि भयाद्रवन्ति सगौरकृष्णाः शरभाश्च मर्यः वृकावराः महिषर्क्षशल्या गोपुच्छसाला वृकमर्कटाश्च अन्यत्र क्षुद्रा हरिणाः शशादयश्चरन्त्यभीता यदनुग्रहेण सघर्मतप्तः करिभिः करेणुभिर्वृतो मदच्युत्कलभैरनुद्रुतः गिरिङ्गरिम्णा परितः प्रकम्पयन्निषेव्यमाणोऽलिकुलैर्मदाशनैः सरोनिलं पङ्कजरेणुरोषितं जिघ्रन् विदूरान्मदविह्वले क्षणः
वृतस्वयूथेन तृषार्दितेन तत्सरोवराभ्यासमधागमद्रुतम् विगाह्य तस्मिन्नमृताम्बुनिर्मलं हेमारविन्दोत्पलरेणुवासितम् पपूनिकामन्निजपुष्करोद्धृतमात्मानमद्भिस्नपयन् गतक्लमः स्वपुष्करेणोद्धृतशीकराम्बुभिर्निपाययन् संस्नपयन् यथा गृही घृणीकरेणोः कलभांश्च दुर्मदो नाचष्टकृच्छृङ्कृपणो जमायया तन्तत्र कश्चिन्नृपदैव चोदितो ग्राहो बलीयांश्चरणेरुषाग्रहीत् यदृच्छजैवं व्यसनं गतो गजो यथा बलं सोऽतिबलो विचक्रमे तथा तुरञ्यूथपतिं करेण वो विकृष्यमाणन्तरसा बलीयसा विचुक्रुशुर्दीनधियो परे गजाः पार्ष्णिग्रहास्तारयितुं न चाशकन् नियुध्यतोरेवमिभेन्द्रनक्रयोर्विकर्षतोरन्तरतो बहिर्मिथः समाः सहस्रं व्यगमन्महीपते सप्राणयोश्चित्रममं सतामराः ततो गजेन्द्रस्य मनोबलौजसाङ्कालेन दीर्घेण महानभूद्व्ययः विकृष्यमाणस्य जले वसीदतो विपर्ययो भूत्सकलञ्जलौकसः इत्थं गजेन्द्रस्य यदापसङ्कटं प्राणस्य देहे विवशो यदृच्छया अपारयन्नात्मविमोक्षणे चिरं दध्याविमां बुद्धिमथाभ्यपद्यत नमामि मे ज्ञातय आतुरङ्गजाः कुतः करिण्यः प्रभवन्ति मोचितुम् ग्राहेण पाशेन विधातुरावृतोऽप्यहं च तं यामि परम्परायणम् यः कश्चनेशो बलिनोऽन्तकोरगात् प्रचण्डवेगादभिधावतो भृशम् भीतं प्रपन्नं परिपाति यद्भयान् मृत्युः प्रधावत्यरणन्तमीमहि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मन्वन्तरानुवर्णने गजेन्द्रोपाख्याने द्वितीयोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।